నెల్లూరు రూరల్ ఎమ్మెల్యే కోటమిరెడ్డి శ్రీధర్ రెడ్డి జన్మదినాన్ని పురస్కరించుకుని పొట్టేపాలెం ఆంజనేయ స్వామి గుడిలో శ్రీ వేదగిరి లక్ష్మీ నరసింహస్వామి దేవస్థానం మాజీ చైర్మన్ ఇందుపూరి శ్రీనివాసులరెడ్డి ఆధ్వర్యంలో ప్రత్యేక పూజలు నిర్వహించారు. नामधेयस्य धर्मपत्नी समेत कोटमरेड्डी सुजिता नामधेयस्य लक्ष्मी हैन्दवी नामधेयस्य बालानन्दरेड्डी नामधेयस्य संयुक्ता नामधेयस्य साई वैष्णवी नामधेयस्य नवीन नामधेयस्य अर्जुन वीर नामधेयस्य सहकुटुम्बानां क्षेमस्थैर्यधैर्य विजय अभय आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम इष्टकाम्यार्थ सिद्ध्यर्थम मनोवांछा फल सिद्ध्यर्थम पुत्रपौत्राभि सिद्ध्यर्थम आरोग्य वृद्धि सिद्ध्यर्थम नानाविध सौभाग्य सिद्ध्यर्थम श्री अभयांजनेय स्वामी श्री अभयांजनेय स्वामी प्रीत्यर्थम यावत् अष्टोत्तर आंजनेयाय नमः, हनुमते नमः, रामदूताय नमः, रामदूताय नमः, अशोकावनिकाक्षेत्रे नमः, आशात्मजाय नमः, सीतादेवी मुद्रप्रदाय नमः, अशोकावनिकाक्षेत्रे नमः, सर्वमाया विमोचनाय नमः, सर्वबन्ध विमोचनाय नमः, रक्षोविनाशकारकाय नमः, सर्वरोग निवारणाय नमः, सर्वरोगहरे नमः, भीमसेन सहाय पुत्रे नमः, प्राणदात्रे नमः, मनोजनाय नमः, मारुतात्मजाय नमः, कपीश्वराय नमः, महाकायाय नमः, सर्वरोगनिवारणाय नमः, फलसिद्धिकराय नमः, ओम कपिसेनायकाय नमः, ओम कुमाराय नमः, रामभक्ताय नमः, ओम भक्तवत्सलाय नमः, ओम दीनबन्धवे नमः, ओम वाजिने नमः, ओम कालाय नमः, गणपते नमः, ओम विष्णुताय नमः, ओम योगिने नमः, ओम रामकदारोणाय नमः, ओम सीताकृष्णपविताय नमः, ओम भद्रदृष्टाय नमः, ओम रंगनाथाय नमः। श्री अभयांजनेय स्वामी पूजां समर्पयामि। सर्वव्याधि निवारणं ఉంటే సార్ నువ్వు పట్టకుండా आरोग्य दीर्घायुष्मान भव, दीर्घायुष्मान भव, दीर्घायुष्मान भव, दीर्घायुष्मान आरोग्याभिवृद्धि सिद्धिरस्तु, दीर्घायुष्मान भव, दीर्घायुष्मान व्यापार। బాబున్నా బాబా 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 ఎమ్మెల్యే విశ్వావసనామ సంవత్సరే దక్షిణాయనే శరదృతుమాసే శుక్లపక్షే పంచమి శుభతిథో వాసరస్థ భార్గవాసరయుక్తాయాం చిట్టేన గోత్రస్య కోటంరెడ్డి గారి నామధేయస్య ధర్మపత్ని సమేత కోటంరెడ్డి సుజిత నామధేయస్య లక్ష్మీ హైందవి నామధేయస్య బాలానందరెడ్డి నామధేయస్య संयुक्त नामधेयस्य साई वैष्णवी नामधेयस्य नवीन नामधेयस्य अर्जुन वीर नामधेयस्य सहकुटुम्बानां क्षेमस्थैर्य धैर्य विजय अभयायु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं मनोवाञ्छा फल सिद्ध्यर्थं पुत्रपौत्राभिसिद्ध्यर्थं आरोग्याभिवृद्धि सिद्ध्यर्थं नानाविध सौभाग्य सिद्ध्यर्थं श्री अभयांजनेय स्वामी श्री अभयांजनेय स्वामी प्रीत्यर्थं यावत् अष्टोत्तर आंजनेयाय नमः हनुमते नमः रामदूताय नमः रामभक्ताय नमः अशोकावनिकाक्षेत्रे नमः आत्मजाय नमः सीतादेवी नायकाय नमः अशोकावनिकाक्षेत्रे नमः सर्वमायाविमर्जनाय नमः सर्वबन्धविमोचने नमः रक्षोविघ्नकारकाय नमः सर्वरोगनिवारणाय नमः सर्वरोगहरे नमः भीमसेन सहाय पुत्रे नमः प्राणदात्रे नमः मनोजनाय नमः मारुतात्मजाय नमः कपीश्वराय नमः महाकायाय नमः सर्वरोगनिवारणाय नमः फलसिद्धिकराय नमः ॐ कपिसेनायकाय नमः ॐ कुमाराय नमः रामभक्ताय नमः ॐ भक्तवत्सलाय नमः ॐ दीनबन्धवे नमः ॐ वाग्मिने नमः ॐ ओंकाराय नमः गणपतये नमः ॐ विष्णुराय नमः ॐ योगिने नमः ॐ रामकथालोलाय नमः ॐ सीताकृष्णपविताय नमः ॐ भद्रदृष्टाय नमः ॐ रत्नकाय नमः इति श्री अभयांजनेय स्वामी अष्टोत्तर पूजां समर्पयामि। సర్వవ్యాధి నివారణ వీలేవా ఉంటే సార్ నువ్వు బట్ట కొన్నాను. ఆరోగ్య దీర్ఘాయుష్మాన్ భవ దీర్ఘాయుష్మాన్ దీర్ఘాయుష్మాన్ భవ దీర్ఘాయుష్మాన్ ఆరోగ్యాభివృద్ధి సిద్ధిరస్సు దీర్ఘాయుష్మాన్ భవ దీర్ఘాయుష్మాన్ బాబనా బాబా బాబా బాబా।